सरस्वती नृत्यतु वाच्य मे सदा सुप्रभातं स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। अद्य वयं गृहं शून्यं सुतां विना इति पाठस्य अभ्यासं पठामः। वयं गतकक्षायाम् एतस्य पाठस्य अवगमनं सम्पादितवन्तः यत् शालिनी ग्रीष्मावकाशे स्वस्य भ्रातुः गृहं गच्छति। तत्र पश्यति स्वभातृजाया अतीव क्लिन्ना वर्तते, अतीव दुःखिता आसीत्। यद्यपि सा कारणं पृच्छति तथापि भ्रातृजाया कारणं न वदति। अनन्तरं तस्य भ्राता यदा उपविष्टः भवति तदानीं सः वदति यत् त्वं श्वः भ्रातृजायया सह वैद्यालयं गच्छ, यथा वैद्यः वदति तथा कुरु। यतः तस्य राकेशस्य कार्यालये सत्वरं तत्र एका गोष्ठी निश्चिता भवति। एवं वैद्यालयस्य गमनसमये माला, भ्रातृजाया माला वदति यत् तव भ्राता मम कुक्षि विद्यमानं बालं पुत्रो वा पुत्री वा इति ज्ञातुम् इच्छति, अतः अद्य मां वैद्यालयं प्रेषयन् अस्ति इति वदति। एतत् श्रुत्वा मालिनी अतीव क्रुद्धा भवति। क्रुद्धा भूत्वा वदति एतस्य परीक्षणस्य आवश्यकता नास्ति, लिङ्गपरीक्षणं न अनावश्यकं, यतः षण्मासानन्तरं तु तत् अवश्यमेव ज्ञायते एव। सः पुत्री वा भवतु पुत्रो वा भवतु उभौ अपि समानौ इति आगत्य स्वस्य भ्रातरं कथयति। भगिन्याः वचनैः एतस्य ज्ञानं परिवर्तते, चक्षुरुन्मीलितं भवति, एवं सः अपि परिवर्तितः भवति। सः जानाति यत् यत्र नार्यः पूज्यन्ते तत्र देवताः रमन्ते इति जानाति। यतः अस्मिन् आधुनिके प्रपञ्चे बह्वीः कन्याः सन्ति याः कृतभूरिपरिश्रमः वर्तन्ते। यत्र वेदादिकाले गार्गी आसीत्, एवं झांसी राणी लक्ष्मीबाई आसीत्, कल्पना चावला अस्ति, एवमेव साइना नेहवाल अस्ति। एताः अतीव स्वस्य मनोबलेन दिग्विजयं प्राप्तवत्यः सन्ति। अतः सर्वेपि समानाः। अस्माकं सर्वकारस्य सूचना वर्तते, पुत्रीं रक्षा पुत्रीं पाठय, बेटी बचाओ बेटी पढ़ाओ इति कार्यक्रमस्य अस्माभिः सफलता सम्पादनार्थं सर्वैः प्रयत्नः कर्तव्यः वर्तते। अद्य वयम् अभ्यासं पठामः। अधोलिखितानां प्रश्नानाम् उत्तराणि संस्कृतभाषया लिखताम्। Please write the answers in Sanskrit in full sentences. दिष्ट्या का समागता, दिष्ट्या का समागता आसीत्। भवन्तः जानन्ति एव, लिखन्तु उत्तरं। दिष्ट्या शालिनी समागता, दिष्ट्या शालिनी समागता। राकेशस्य कार्यालये का निश्चिता, राकेशस्य कार्यालये का निश्चिता। उत्तरं लिखन्तु। राकेशस्य कार्यालये गोष्ठी निश्चिता, राकेशस्य कार्यालये गोष्ठी निश्चिता। तृतीयः प्रश्नः, राकेशः शालिनीं कुत्र गन्तुं कथयति। उत्तरं, राकेशः शालिनीं चिकित्सालयं गन्तुं कथयति। चतुर्थः प्रश्नः, सायंकाले भ्राता कार्यालयात् आगत्य किं करोति। सायंकाले भ्राता कार्यालयात् आगत्य किं करोति। पश्यन्तु, अत्र उत्तरं वर्तते।
एकं क्षणं सायंकाले भ्राता कार्यालयात् आगत्य किं करोति इति पश्यन्तु। सायंकाले भ्राता आगत्य हस्तपादादिकं प्रक्षाल्य वस्त्राणि च परिवर्त्य पूजागृहं गत्वा दीपं प्रज्वालयति, भवानी स्तुतिं चापि करोति। पुनः एकवारं वदामि। सायंकाले भ्राता आगत्य हस्तपादादिकं प्रक्षाल्य वस्त्राणि च परिवर्त्य पूजागृहं गत्वा दीपं प्रज्वालयति, भवानी स्तुतिं चापि करोति इति एतस्य प्रश्नस्य उत्तरं भवति। राकेशः कस्याः तिरस्कारं करोति? राकेशः कस्याः तिरस्कारं करोति? राकेशः पुत्र्याः तिरस्कारं करोति। राकेशः पुत्र्याः तिरस्कारं करोति। शालिनी भ्रातरं कां प्रतिज्ञां कर्तुं कथयति? शालिनी भ्रातरं कां प्रतिज्ञां कर्तुं कथयति? अत्रैव अस्ति, पश्यन्तु। एकं क्षणम्। शालिनी भ्रातरम् आगच्छतु, प्रतिज्ञां करोतु, कन्यायाः रक्षणे तस्याः पठने दत्तचित्तः स्थास्यसि इति प्रतिज्ञां करोतु इति वदति। इति प्रतिज्ञां करोति। यत्र नार्यः न पूज्यन्ते तत्र किं भवति? यत्र नार्यः न पूज्यन्ते, यत्र नार्यः न पूज्यन्ते सर्वाः तत्र अफलाः क्रियाः भवन्ति। यत्र नार्यस्तु न पूज्यन्ते तत्र सर्वाः अफलाः क्रियाः भवन्ति। सर्वाः क्रियाः अफलाः निष्फलाः भविष्यन्ति। द्वितीयः अभ्यासः अस्ति अधोलिखितानां पदानां संस्कृतरूपं तत्समरूपं लिखता इति। प्रथमं खोक् नाम कुक्षी, साथ साकं, गोद गर्भ, भाई भ्राता, कुआ कूपः, दूध दुग्धम, कोक कुक्षी, साथ साकम, गोद गर्भ, भाई भ्राता, कुआ कूपः, दूध। तृतीयम् उदाहरणम् अनुसृत्य कोष्टक प्रदत्तेषु पदेषु तृतीया विभक्तिं प्रयुज्य रिक्तस्थानानि पूरयताम्। तृतीया विभक्तिः पूजनीया अस्ति मातृशब्दस्य। प्रथमं मात्रा सह, माता मातरौ मातरः, मातरं मातरौ मातृः, मात्रा इति तृतीया। मात्रा सह पुत्री गच्छति। द्वितीयं डैश विना विद्या न लभ्यते। परिश्रम शब्दः रामशब्दवत्। परिश्रमः, परिश्रमौ, परिश्रमाः, परिश्रमं, परिश्रमौ, परिश्रमान्, परिश्रमेण। तृतीया विभक्ति किं भवति? परिश्रमेण इति भवति। छात्रः डैश लिखति। लेखनी ईकारान्त स्त्रीलिंग शब्दः नदी शब्दवत्। लेखनी, लेखन्यौ, लेखन्यः, लेखनीं, लेखन्यौ, लेखनीः, लेखन्या। तृतीया विभक्ति किं भवति? लेखन्या। छात्रः लेखन्या लिखति। सूरदासः डैश अंधः आसीत्। सूरदासः अंधः। अत्र अस्माभिः द्रष्टव्यं नेत्रं द्वे अर्थात द्विवचने एव लेखनीयं। तृतीया विभक्ति द्विवचनं, यतः अत्र नेत्रद्वयं भवति मनुष्याणां। नेत्रं नेत्रे नेत्राणि, नेत्रं नेत्रे नेत्राणि, नेत्रेण नेत्राभ्याम्। अत्र किं लेखनीयं?
सूरदासः नेत्राभ्याम् अन्धः आसीत्। सूरदासः नेत्राभ्याम् अन्धः आसीत् इति लेखनीयम्। अवगतम्? एवमेव सः डैश् साकं समयं यापयति। मित्रशब्दः। मित्रं मित्रे मित्राणि, मित्रं मित्रे मित्राणि, मित्रेण मित्रेण साकं समयं यापयति। पुनरेकवारं सर्वेषाम् उत्तराणि वदामि। परिश्रमेण विना विद्या न लभ्यते। परिश्रमेण। छात्रः लेखन्या लिखति। लेखन्या। सूरदासः नेत्राभ्याम् अन्धः आसीत्। नेत्राभ्याम्। सः मित्रेण साकं समयं यापयति। मित्रेण। चतुर्थः अभ्यासः अस्ति। कस्तम्भे विशेषणपदं दत्तं, खस्तम्भे विशेष्यपदं दत्तं। तयोर्मेलनं कुरुताम्। भवन्तः जानन्ति एव विशेष्यं यस्मिन् लिङ्गे यस्मिन् वचने यस्यां विभक्तौ भवति, विशेषणम् अपि तस्मिन् लिङ्गे तस्मिन् वचने तस्यां विभक्तौ भवति। यथा स्वस्था स्त्रीलिङ्गे स्वस्था मनोदशा। स्वस्था मनोदशा। महत्वपूर्णा गोष्ठी। महत्वपूर्णा गोष्ठी। जघन्यं। जघन्यं नाम परमनिन्द्यं। जघन्यं कृत्यं। जघन्यं कृत्यं। क्रीडन्ती पुत्री। क्रीडन् पुत्रः, क्रीडन्ती पुत्री। कुत्सिता वृत्तिः। कुत्सिता वृत्तिः इति भवति। पञ्चमः अभ्यासः अस्ति। अधोलिखितानां पदानां विलोमपदं पाठात् चित्वा लिखत। विलोमपदानि पाठात् चित्वा लिखत। श्वः अद्य। श्वः अद्य। प्रसन्ना। प्रसन्ना खिन्ना। प्रसन्ना खिन्ना इति भवति। वरिष्ठा। खिन्ना इति पदं प्रयुक्तं वा? सा कथं दृश्यते भ्रातृजाया? अत्र पाठे तु प्रसन्ना इत्यस्य विलोमपदम् उदासीना इति अस्ति। वरिष्ठा कनिष्ठा। प्रशंसितं निन्दितं। प्रकाशः अंधकारः। प्रकाशः अंधकारः। सफलाः असफलाः। सफलाः असफलाः। निरर्थकः सार्थकः। निरर्थकः सार्थकः भवति। षष्ठः अभ्यासः। रेखाङ्कितपदमाधृत्य प्रश्ननिर्माणं कुरुताम्। भवन्तः जानन्ति एव प्रश्ननिर्माणं। पश्यामः। प्रसन्नतायाः विषयोऽयम्। प्रसन्नतायाः। प्रसन्नता आकारान्त स्त्रीलिङ्ग। षष्ठी विभक्ति एकवचनं। तर्हि किं भवति? कस्याः विषयोऽयम्। कस्याः विषयोऽयम्। सर्वकारस्य घोषणा अस्ति। कस्य घोषणा अस्ति? अहं स्वापराधं स्वीकरोमि। अहं किं स्वीकरोमि? समयात् पूर्वम् आयासं करोषि। कस्मात् पूर्वम् आयासं करोषि? अंबिका क्रोढे उपविशति। अंबिका कुत्र उपविशति? अंबिका कुत्र उपविशति? प्रसन्नतायाः कस्याः? सर्वकारस्य कस्य? स्वापराधं कं? समयात् कस्मात्? क्रोढे कुत्र?
सप्तमः अभ्यासः अन्तिमः अभ्यासः वर्तते। अधोलिखिते सन्धिविच्छेदे रिक्तस्थानानि पूरयत। नोक्तवती न अधिकम् उक्तवती। सहसैव सहसा अधिकम् एव वृद्धिसन्धिः। परामर्शानुसारं परामर्श अधिकम् अनुसारं सवर्णदीर्घसन्धिः। वधार्हा वध अधिकम् अर्हा वधार्हा सवर्णदीर्घसन्धिः। अधुनैव जस्ट लाइक सहसैव, अधुनैव अधुना अधिकम् एव अधुनैव। प्रवृत्तोपि प्रवृत्तः अधिकम् अपि प्रवृत्तः अधिकम् अपि इति भवति। एतेन गृहं शून्यं सुतां विना इति पाठः परिसमाप्तः अस्ति। अभ्यासः अपि परिसमाप्तः। भवतु शुभदिनं, भवतु अनुदिनं। धन्यवादाः।